अष्टाधिकशततमः सर्गः। जाबालिवाक्यम् आश्वासयन्तं भरतं जाबालिर्ब्राह्मणोत्तमः। उवाच रामं धर्मज्ञं धर्मपेतमिदं वचः। साधुराघवमाभूत्य बुद्धिरेव निरर्थिका। प्राकृतस्य नरस्येव ह्यार्बुद्धेर्मनस्विनः। कः कस्य पुरुषो बन्धुः किं कार्यं कस्य केनचित्। यदेको जायते जन्तुः एक एव विनश्यति। तस्मान्माता पिता चेति रामसज्जेत यो नरः। उन्मत्त इव सज्ञेयो नास्ति कश्चिद्धि कस्यचित्। यथा ग्रामान्तरं गच्छन् नरः कश्चित् क्वचिद्वसेत्। उत्सृज्य च तमावासं प्रतिष्ठेतापरेहनि। एवमेव मनुष्याणां पिता माता गृहं वसो। आवासमात्रं काकुत्स्थः सज्जन्ते नात्र सज्जनाः। पितृराज्यं परित्यज्य स नार्हसि नरोत्तमा। आस्थातुं कापदं दुःखं विषमं बहुकण्टकं। समृद्धायामयोध्यायामात्मानमभिषेचय। एकवेणीधरा हि त्वां नगरी सम्प्रतीक्षते। राजभोगाननुभवन् महार्हान् पार्थिवात्मजा। विहर त्वमयोध्यायां यथा शक्रस्त्रिविष्टपे। न ते कश्चिद्दशरथस्त्वं च तस्य न कश्चन। अन्यो राजा त्वमन्यस्यस्मात् कुरु यदुच्यते। बीजमात्रं पिता जन्तोश्शुक्लं शोणितमेव च। संयुक्तमृतुमन्मात्रा पुरुषस्येह जन्म यत्। गतः स नृपतिस्तत्र गन्तव्यं यत्र तेन वै। प्रवृत्तिरेषा मर्त्यानां त्वं तु मिथ्या विहन्यसे। अर्थधर्मपरा ये तास्तां शोचामि नेतरान्। ते हि दुःखमिह प्राप्य विनाशं प्रेत्यभेचिरे। अष्टकापितदैवत्यमित्ययं प्रसृतो जनः। अन्नस्योपद्रवं पश्य मृतो हि किमशिष्यति। यदि भुक्तमिहान्येन देहमन्यस्व गच्छति। दद्यात् प्रवसतः श्राद्धन्न तत् पथ्यशनं भवेत्। दानसंवननाह्येते ग्रन्था मेधाविभिः कृताः। यजस्व देहि दीक्षस्व तपस्तप्यस्व सन्त्यज। स नास्ति परिमित्येव कुरु बुद्धिं महामते। प्रत्यक्षं यत्तदातिष्ठ परोक्षं पृष्ठतः कुरु। सतां बुद्धिं पुरस्कृत्य सर्वलोकनिदर्शिनीं। राज्यं त्वं प्रतिगृह्णीष्व भरतेन प्रसादितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे जाबालिवाक्यं अष्टाधिकशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।